नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं त्रयोदश भागस्य शिशुपालपद महाकाव्यस्य प्रश्नोत्तरस्य विषये आलोचनां करिष्यामः। तर्हि अयान्तु विषयारम्भं कुर्मः। सरोष शब्दस्यार्थः कः? शकोपः अथवा सक्रोधः। पराङ्मुखीकृता इत्यस्यार्थः कः? विमुखी विहिता परावर्तिता इत्यर्थः। उरगाः कः? सर्पाः। उरगराजाः कः? सर्पराज वासुकी अथवा अनन्ताः। रज्जुः का? पाशाः। पाशास्त्रं कस्य भवति? वरुणस्य। जवः शब्दस्यार्थः कः? शीघ्रं। कः? वरुणस्य कंठे पाशं न्यपातयत् रावणः। रावणः वरुणस्य पाशास्त्रं वरुणस्य कस्मिन् स्थाने अपातयत्? कंठे। नागपाशः कस्य आसीत्? रावणस्य। साध्वसम् इत्युक्ते किं भयं? प्रहर्ता कः? वरुणः। प्रहारकः कः? वरुणः। रावणः किरास्त्रेण वरुणस्य कंठं बद्धम् अकरोत् नागास्त्रेण। परेताः कः? यमाः। अन्यपक्षे प्रेताः। परेतभर्ता कः? यमाः। यमस्य वाहनं किं? महिषाः। महिषवाहनाः कः? यमाः। कृष्णस्य धनुषाः नाम किं? सारंगधनुः। उत्खाताः इत्यस्यार्थः कः? उत्पाटिताः। विषाणं किं? शृंगम्। त्रपा का? लज्जा अथवा व्रीडा। आनतशीराः कः? महिषाः। अन्यपक्षे सर्पराज वासुकी। अत्यन्तं त्रपां कः? अन्वभूत यमाः। भरः शब्दस्यार्थः कः? भाराः। रावणः कस्य शृंगमण्डलम् उत्पाटितवान्? महिषस्य। कः स्वशिर लज्जापूर्वकमधरत्? यमवाहन महिषाः। शिरः कः? वारंवारं नतम् अकरोत्? महिषाः। स्पृशन् कीदृशोऽयं प्रयोगाः? शत्रुप्रत्ययान्त कृदन्त प्रयोगाः। घर्मोदकाः कः? श्वेतबिन्दुः। अहस्कराः कः? सूर्याः। नर्मसचिवाः कः? प्रसाधकाः। नर्मसचिवाः काः? सज्जयन्ती राज्ञीः अथवा महिषीः। सूर्याषाढमासे कस्मात् भयात् रावणमहिषी न स्पृशत्? रावणभयात्। मुक्ता समानाः श्वेतबिन्दवः कासां शरीरात् न्यवीरन्? रावणस्त्रीणाम्। रावणभयात् कः? ऋतुः। अधिककिरणं नैव पातयामास? ग्रीष्म ऋतुः। कला का? सौंदर्यम् अथवा शिल्पकला। समग्रकलया कस्य गृहम् अशोभत? रावणस्य। मनस्विनी का? मानिनी स्त्रीः। पटीयान् एतस्यार्थः कः? चतुराः। अन्यपक्षे रावणः मानिनीनां मानभंगे कः? पटीयान् आसीत्? रावणः। विलासिनाः के भवन्ति? शृंगारिणाः। शृंगारी कः? आसीत्? रावणः। नर्मसचिवाः के? सुरतक्रीडा सचिवत्वं
ये कुर्वन्ति ते एव नर्म सचिवाः भवन्ति। इंदुः का चंद्रः नर्म सचिवस्य किं तावल्लक्षणं भवति। सेवाभिज्ञ कलादक्षः शुचि विस्मरतः सदा स्यात् नर्म सचिवस्तस्य कुपितस्त्रिप्रसादकाः। चंद्रे कति कलाः भवन्ति षोडश कलाः। विलासिन्याः कस्य निकटे रतिं वितन्वन् रावणस्य। विदग्ध शब्दस्यार्थः कः चतुराः पंडिताः। विदग्ध लीलां कः प्रादर्शयत् रावणाः। अद्य एतावत्पर्यन्तं त्रयोदश भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः चतुर्दश भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।